सर्वेभ्यः नमस्काराः। सर्वेभ्यः राम राम राम। अष्टाध्यायी सूत्रार्थ प्रवेशः, द्वितीयो भागः, द्वितीयाध्यायः, द्वितीयः पाठः। आदौ मङ्गलश्लोकान् पठामः। ॐ येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धूता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानदं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। गतदिने अस्माभिः द्वितीयाध्यायस्य प्रथमपादस्य प्रारम्भे आरम्भे उक्तानि सूत्राणि अस्माभिः चिन्तितानि चर्चितानि च। तत्र पदसम्बन्धि यत् कार्यं तत् समर्थाश्रितं भवति, यत् सामर्थ्यं न भवति, पदानां परस्परं सङ्गतार्थता न भवति, तर्हि तत्र समासः अथवा पदसम्बन्धिकार्यं न भवति, सामर्थ्याश्रिते एव पदकार्यं भवति इति सूत्रकारः आदौ उक्त्वा परिभाषासूत्रं कृत्वा सः सुपा इति पर्यन्तं सुबन्तं सुबन्तेन सह समस्यते, अन्येन सह न इति उक्त्वा इदानीं प्रथमतः अव्ययीभावसंज्ञां शास्ति। अव्ययीभावसमासस्य आरम्भे अव्ययीभावसंज्ञां शास्ति। अव्ययीभावः इति सूत्रम्। अव्ययीभावः इति एकमेव पदम्, प्रथमा विभक्तिः एकवचनान्तम्। अव्ययीभावः इति संज्ञासूत्रम्। अव्ययीभावः इति संज्ञा क्रियते। अव्ययीभावः इत्यत्रैव च्वि प्रत्ययः अन्तर्भूतः वर्तते। यत् अव्ययं नास्ति तद् अव्ययं भवति, अव्ययं सम्पद्यते इति अव्ययीभावः। अव्ययं नाम यत् न व्येति, यत् व्यत्यासं न एति, विगतं रूपं न एति, विरूपं न एति, तत् अव्ययम्। यत् न व्येति तत् अव्ययम् इति उच्यते। यत् अव्ययं नास्ति, अव्ययं सम्पद्यते, स अव्ययी भावः इति उच्यते। च, अपि, तु, हि, एव एते शब्दाः तावत् अव्ययम्। एतादृशम् अव्ययम्, एते अव्ययम्, परन्तु ये च अव्ययानि न सन्ति, अव्ययं सम्पद्यन्ते, ते अव्ययी भावः। नाम इतः परं येषां समसनं क्रियते, समासः क्रियते, ते अव्ययीभावसंज्ञां प्राप्य अव्ययं भवन्ति। पूर्वम् अव्ययं न, इदानीम् अव्ययरूपेण परिवर्तितं भवति, अतः अव्ययी भावः इति उच्यते। अव्ययी भावः स समासः। अत्र एतत् सर्वम् अनुवर्तमानमस्ति। आकडारात् एका संज्ञा, प्राकडारात् समासः, अव्ययी भावः, सः सुपा, सर्वम्। सुबन्तं सुबन्तेन सह समस्यते। अग्रे कीदृशं सुबन्तम्? अव्ययं सुबन्तं समर्थेन सुबन्तेन सह समस्यते। अव्ययीभावः समासः च इति संज्ञाद्वयम्। अव्ययीभावः अस्मात् सूत्रात् अग्रे इदं च अधिकारसूत्रमपि अस्ति। संज्ञासूत्रं तथैव अधिकारसूत्रमपि। अन्यपदार्थे च संज्ञायाम् इति सूत्रमस्ति अस्मिन्नेव पादे। अस्य अनन्तरं तत्पुरुषः इति अन्यत् प्रकरणं सूत्रकारः तत्र वक्ष्यति। तस्मात् पूर्वम् अन्यपदार्थे च संज्ञायाम् इति सूत्रपर्यन्तं यावत् अस्य सूत्रस्य अधिकारः भवति, तावत्पर्यन्तम् अव्ययीभावः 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 इति अधिक्रियते इति। संज्ञासूत्रम् अधिकारसूत्रं च। अस्मात् सूत्रात् अग्रे अन्यपदार्थे च संज्ञायाम् इति सूत्रपर्यन्तम् अव्ययीभावः इति अधिक्रियते।
अव्ययीभावसंज्ञां शास्ति। समसनम् अव्ययीभावः इति संज्ञा च। एतदुभयम् अग्रे भवति। अव्ययीभावः इति संज्ञाकरणस्य किं प्रयोजनं? केवलं समासः इति एतावता सर्वं सिद्धं न भवति वा इति चेत् अव्ययीभावः इति पृथक् संज्ञाकरणस्य एतत् प्रयोजनं भवति। पश्यामः। अपविष्णु। अपविष्णु नाम अप इति शब्दस्य वर्जने अर्थे कर्मप्रवचनीय संज्ञा क्रियते। अपपरिवर्जने इति सूत्रं तत्र प्रथमाध्यायस्य चतुर्थे पादे कर्मप्रवचनीय प्रकरणे उक्तमेव अस्ति। तादृशस्य अपशब्दस्य एव अत्र ग्रहणम्। अप इति वर्जनं। विष्णोः विष्णुं वर्जयित्वा इति अर्थः। विष्णोः अप इत्यस्मिन् अर्थे। विष्णोः अप अत्र पञ्चम्यन्तं विष्णुपदम्। अप इति वर्जनार्थे अव्ययम्। अपपरिबहिरञ्चवः पञ्चम्या इति एकं सूत्रम्। अग्रे अस्मिन्नेव पादे अग्रे वक्ष्यते सूत्रकारः। इति अनेन सूत्रेण अप परि बहि इत्येते सुबन्ताः अव्ययसंज्ञकाः। तथैव अञ्चु धातोः सिद्धाः सुबन्ताः प्राक् प्रत्यङ्क् प्रत्यक् इति सर्वं सुबन्ताः पञ्चम्यन्तेन सुबन्तेन समस्यन्ते। तस्य अव्ययीभावः इति संज्ञा क्रियते। इति संज्ञा प्रकृतसूत्रेण। अव्ययीभावः इति संज्ञा तावत् अनेन सूत्रेण अस्य अधिकारः वर्तते इति कारणेन। इतः परं समासः क्रियते अव्ययीभावः इति संज्ञा तस्य भवति। विष्णोः अप इति अपविष्णु। विष्णोः अप विष्णुप इति किमर्थं न अपविष्णु इति कथं पश्यामः। विष्णोः अप इति विग्रहवाक्यम्। अव्ययीभावश्च इति अनेन सह अनेन समासः क्रियते। अव्ययीभावश्च इत्यनेन अव्ययीभावसमासस्य अव्ययसंज्ञा च क्रियते। अव्ययीभावः इति संज्ञा तावत् अनेन कृता। संज्ञा अव्ययसंज्ञा केन भवति? अव्ययीभावश्च इति सूत्रम्। द्वितीयाध्यायस्य चतुर्थे पादे स नपुंसकम् अव्ययीभावश्च तत्पुरुषोऽनैं कर्मधारजः इति अग्रे तत्र वर्तते। स नपुंसकम् इत्यस्य अनन्तरम् अव्ययीभावश्च इति सूत्रम्। समाहारद्वन्द्वसमासः नपुंसकलिङ्गौ भवति। नपुंसकलिङ्गे प्रयुज्यते स नपुंसकम्। तदनन्तरम् इदं सूत्रम् अव्ययीभावः। अव्ययीभावः च नपुंसकं भवति इति। क्षम्यताम्। इत्यनेन अव्ययीभावसमासस्य अव्ययसंज्ञा क्रियते। अपविष्णु इत्यस्य कृत्तद्धितसमासाश्च इत्यनेन प्रातिपदिकसंज्ञा क्रियते। क्षम्यतां, तत्र अव्ययसंज्ञा तेन सूत्रेण न। अव्ययीभावश्च इति सूत्रं तत्र अस्ति। अव्ययीभावः अव्ययीभावश्च इति सूत्रं नपुंसकलिङ्गविधायकम् इदं सूत्रम् अव्ययसंज्ञाविधायकम् अन्यदेव अस्ति। अव्ययीभावश्च इति एकं सूत्रं प्रथमपादे अपि अस्ति। कुत्र सूत्रं स्वरादिनिपातम् अव्ययं तद्धितश्च सर्वविभक्तिः कृन् मेजन्तः त्वातोसं कसुनः अव्ययीभावश्च इति एकं सूत्रम्। अत्र संख्या सम्यक् न दत्ता। अव्ययीभावश्च इति एकं सूत्रं प्रथमपादे अपि अस्ति। प्रथमाध्यायस्य प्रथमे पादे अपि अस्ति। अव्ययीभावश्च इति सूत्रेण अव्ययसंज्ञा क्रियते। अपविष्णु इति इत्यस्य कृत्तद्धितसमासाश्च इत्यनेन प्रातिपदिकसंज्ञा प्रातिपदिकसंज्ञा अपि अस्ति समासः इति कारणेन। ततः एकत्वविवक्षायां सु तस्य अपविष्णु सु इति स्थिते अपविष्णु इत्यस्य अव्ययत्वात् अव्ययादाप्सुपः इति सूत्रेण सु इत्यस्य अदर्शनं भवति, लुक् भवति। अपविष्णु इत्येव प्रयोगः। प्रक्रिया कथमस्ति? विष्णोः अप इति विग्रहवाक्यं। विष्णोः अप। इदानीम् अप इति अव्ययम्, एवं वा? अव्ययं समस्यते, अव्ययीभावः इति उच्यते। अव्ययं समस्यते, अव्ययीभावः इति समासः इति उच्यते। तत्र प्रथमानिर्दिष्टं किम् इति चेत् अव्ययम् इति प्रथमानिर्दिष्टं। तस्य प्रथमानिर्दिष्टत्वात् पूर्वं प्रयोगः भवति, उपसर्जनं पूर्वं। प्रथमानिर्दिष्टं समास उपसर्जनं पूर्वम् इति नियमात्
अप इति अव्ययस्य उपसर्जनसंज्ञा अस्ति, अतः तस्य पूर्वं प्रयोगः भवति अपविष्णु इति। अस्य इदानीं समासः क्रियते अपविष्णु। अपविष्णु इति समासे कृते मध्ये विभक्ति नाम पञ्चमी विभक्तेः प्रथमा विभक्तेः च अदर्शनं भवति अपविष्णु इति। समस्तं पदम् इदं यदस्ति तस्य अव्ययम् इति संज्ञा अपि अस्ति, अव्ययीभावश्च इति सूत्रेण, तथैव तस्य आ, किं नपुंसकलिङ्गसंज्ञा अपि नपुंसकलिङ्गता अपि भवति, अपि च अव्ययसंज्ञा नपुंसकलिङ्गे महान् क्लेशः नास्ति, तत्र अव्ययसंज्ञा एव भवति। अव्ययसंज्ञायां सत्यां तत्र लिङ्गव्यत्ययः लिङ्गं किमपि न भवति भवतु। किं भवति अपविष्णु इत्यस्य अव्ययसंज्ञा अस्ति इति कारणेन तस्य अनन्तरं विहितस्य सु इत्यस्य सु इति विभक्तिः कथं भवति प्रातिपदिकसंज्ञा समासत्वेन एवं समासः अपविष्णु इति समासः समासस्य प्रातिपदिकसंज्ञा कृत्तद्धितसमासाश्च इति समासत्वात् सु प्रातिपदिकसंज्ञा तदन्तात् सु तस्य अदर्शनम् अव्ययादाप्सुपः अव्ययादुत्तरस्य उत्तरस्य सुपः लुग् भवति अदर्शनं भवति तेन अपविष्णु इति अपविष्णु संसारः अयं संसारः अपविष्णु अयं संसारः विष्णुं वर्जयित्वा तिष्ठति विष्णौ तस्य भक्तिः नास्ति अपविष्णु विष्णुं वर्जयित्वा इत्यर्थः अत्र अव्ययी भावः इति संज्ञाकरणेन किं साधितम् इति चेत् अव्ययी भावश्च इति सूत्रेण अव्ययत्वं साधितम् अव्ययत्वात् सुपः अदर्शनं कृतम् अव्ययादाप्सुपः इति इति अव्ययी भावः इति समासविशेषस्य संज्ञाकरणस्य प्रयोजनम् समासः इति समानं सामान्यं तत्र समासे अपि अव्ययी भावसमासः इति उच्यते अव्ययी भावसमासः किं साधयति अव्ययत्वं साधयति तेन विभक्तेः अदर्शनम् इत्यादिकं सर्वं भवति उपकृष्णं कृष्णस्य समीपम् इति उपकृष्णम् इति अस्ति अव्ययं विभक्ति समीप इति एकं सूत्रमस्ति अव्ययं विभक्ति समीप इति समीपे अर्थे समीपार्थे वर्तमानेन उप इति अव्ययेन सह कृष्णस्य इति सुबन्तेन सह समासः अप इति अव्ययेन सुबन्तं कृष्णस्य इति सुबन्तं समस्यते तस्य अव्ययी भावः इति संज्ञा अनेन प्रकृतसूत्रेण क्रियते तेन कृष्णस्य समीपम् उपकृष्णम् अव्ययी भावश्च इति सूत्रेण अत्रापि संख्याप्रदर्शने दोषः कृतः भवतु अव्ययी भावश्च इति प्रथमाध्याये प्रथमे पादे उच्यमानं सूत्रम् अव्ययी भावश्च इति सूत्रेण अव्ययसंज्ञा क्रियते तेन उपकृष्णं कृष्णस्य समीपं कृष्णस्य उप इति स्यात् कृष्ण ङस् उप सु इति स्थितिः तस्य उप इत्यस्य उपसर्जनसंज्ञा अस्ति इति कारणेन पूर्वं प्रयोगः उपसर्जनं पूर्वम् उप सु कृष्ण ङस् समासः क्रियते समासे कृते विभक्तीनाम् अदर्शनं विभक्त्योः अदर्शनम् उपकृष्ण इति उपकृष्ण इत्यस्य समाससंज्ञा तेन प्रातिपदिकसंज्ञायां सत्याम् एकवचनं सु तस्य अदर्शनम् अदर्शने प्राप्ते अव्ययादाप्सुपः इति अदर्शने प्राप्ते नाव्ययी भावादतोऽन्तु पञ्चम्याः इति एकं सूत्रम् यदि अव्ययम् अकारान्तम् अस्ति चेत् अदन्तम् अकारान्तम् अस्ति चेत् तर्हि सुपः अदर्शनं न भवति अपि तु तत्र अम् इति आदेशः तस्य विधीयते तेन उपकृष्ण इति न भवति उपकृष्णम् इति भवति उपकृष्णं कृष्णस्य समीपम् उपकृष्णं गावः उपकृष्णं गच्छन्ति इत्युक्ते कृष्णस्य समीपं गच्छन्ति एवम् उपकृष्णं गावः व्रजन्ति अव्ययीभावः इति संज्ञाकरणस्य इदं प्रयोजनम् एकं निमिषम्
तत्र अव्ययीभावश्च इति सूत्रं द्विवारं पठ्यते। अव्ययीभावश्च इति अव्ययसंज्ञाकरणे पठ्यते, तथैव नपुंसकविधाने अपि अस्ति। हम्म। यदत्र नपुंसकविधायकमस्ति तत्र तस्य इदं तत्र उल्लेखः क्रियते सदोषः इति।